ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्माकं क्रमे अस्य प्रकरणस्य तत्र 22 पाठः गतपाठः प्रवृत्तः। तस्मिन् 22 पाठे तत्र वयं सर्वादौ वार्तिकं पठितवन्तः। सर्वादेः सादेश्च लुग्वक्तव्यः इति। तेन वार्तिकेन तत्र नाम यः शब्दः सर्वादिः भवति यश्च सादिः भवति तस्मात् तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः क्रियते तस्य प्रत्ययस्य लुक् वक्तव्यः इति तस्य अर्थः दृष्टः। ततश्च तत्र रूपसिद्धिः अस्माभिः कृता। सर्वान् वेदान् अधीते सर्ववेदः इत्येव भवति इति। तस्मात् यः प्रत्ययः तदधीते तद्वेद इत्यस्मिन् अर्थे यः आगतः भवति, अण् वा ठक् वा यः कोऽपि वा, तस्य प्रत्ययस्य तु लोपः भवति इति। अतः सर्ववेदः इत्येव श्रूयते। तत्रैव सर्वतन्त्रः इत्यपि उदाहरणं साधितं, सवार्तिकः इत्यपि उदाहरणं साधितं। ततः एतावत् पठित्वा तदनन्तरं तत्र द्वितन्त्रः इत्यस्मिन् प्रयोगे अपि तदधीते तद्वेद इत्यनेन विहितस्य प्रत्ययस्य अथवा इत्यस्मिन् अर्थे विहितस्य प्रत्ययस्य द्विगोर्लुगनपत्ये इत्यनेन लुक् भवति इति तत्र लुक् प्रसङ्गानुरोधेन सः लुक् अपि अत्र पुनः स्मृतः। तत्र ततः परं वार्तिकं पठितम्। इकन् पदोत्तरपदात् छतषष्ठेः शिकन् पथः इति। पदोत्तरपदं यद्भवति तस्मात् तत्र इकन् इति प्रत्ययः भवति। अपि च शतशब्दात् परतः पथिन् शब्दः भवति अथवा तत्र षष्टिशब्दात् परतः पथिन् शब्दः यदि भवति तर्हि तस्मात् शिकन् इति प्रत्ययः भवति इति पठितं। तेन तत्र अस्माभिः क्रमशः उत्तरपदिकः नाम तदेव उक्ते अर्थे तदधीते तद्वेद इत्यस्मिन् अर्थे तत्र पूर्वपदिकः उत्तरपदिकः शतपथिकः शतपथिकी षष्टिपथिकः षष्टिपथिकी इत्यादीनि रूपाणि साधितानि। तदुत्तरम् अस्माभिः सूत्रं तत्र पठितं, क्रमादिभ्यो वुन् इति। तत्र च क्रमादिगणे पठिताः ये शब्दाः तेभ्यः शब्देभ्यः वुन् इति प्रत्ययः भवति इति पठितं। क्रमकः इति रूपं निर्मितं। तस्य कानिचन तत्र शब्दस्वरूपाणि मूले अपि ग्रन्थकारेण पठितानि। तत्र क्रमपदशिक्षा मीमांसा इति क्रमादिः नाम तेन पदिकः शैक्षिकः मीमांसकः इत्यादीनि रूपाणि अपि भवन्ति इति तत्र पठितम्। ततश्च तत्र सूत्रं पठितम् अस्माभिः अनुब्राह्मणादिनिः इति। अनुब्राह्मणादिनि इत्यस्मिन् सूत्रे तत्र अनुब्राह्मण इत्यस्मात् शब्दात् तत्र तदधीते तद्वेद इत्यस्मिन् अर्थे इनि प्रत्ययः भवति इति। अतः तत्र ब्राह्मणसदृशः ग्रन्थः ब्राह्मणं तदधीते वेत्ति वा इति अनुब्राह्मणी इति रूपस्य सिद्धिः अस्माभिः कृता। अपि च तत्र सिद्धान्तः अपि कश्चन पठितः यत् मत्वर्थीयेन एव इना सिद्धे अणबाधनार्थं तत्र इनि प्रत्ययस्य विधानं क्रियते इति सूत्रस्य प्रयोजनं दृष्टं। ततः परं वसन्तादिभ्यष्ठक् इति तत्र सूत्रम् अपि अस्माभिः पठितं। वसन्तादिगणे यानि उदाहरणानि यानि शब्दस्वरूपाणि पठितानि वर्तन्ते तानि अपि दृष्टानि।
तेभ्यः शब्दस्वरूपेभ्यः तत्र तदधीते तद्वेद इत्यस्मिन् अर्थे वासन्तिकः इत्यादीनि वासन्तिकः इति आथर्वणिकः इति इत्यादीनि रूपाणि भवन्ति। आथर्वणिक इत्यस्मिन् प्रयोगे तु तत्र दाण्डिनायन हास्तिनायन इत्यस्मिन् सूत्रे आथर्वणिक इति शब्दस्य निपातनात् तत्र टिलोपः न भवति इत्यपि अस्माभिः विषयः पूर्वं पठितः विषयः अत्र स्मृतः। ततः परम् अस्माभिः प्रोक्ताल्लुक् इति सूत्रम् आरब्धम्। तत्र नाम प्रोक्तार्थप्रत्ययात् परस्य अध्येतृवेदितृप्रत्ययस्य लुक् स्यात् इति तस्य अर्थः उक्तः। तस्य नाम अस्य सूत्रस्य तत्र अस्माभिः अग्रे सूत्रे नाम साधयिष्यमाणे उदाहरणे प्रवृत्तिः दर्शनीया वर्तते। प्रयोगस्तु वस्तुतः अस्माभिः साधनीयः वर्तते पाणिनीयः इति। अपि च पक्षे तत्र स्त्रीलिङ्गे नैव पक्षे इति न स्त्रीलिङ्गे पाणिनीया इति प्रयोगद्वयं साधनीयं वर्तते। तत्र यः प्रत्ययः उच्यते नाम तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः उच्यते तस्य प्रत्ययस्य लुक् एतेन प्रोक्ता लुक् इत्यनेन अग्रे करिष्यते सर्वान्ते। परन्तु आदौ तदर्थम् अस्माभिः केनचन एकेन क्रमेण गन्तव्यं भविष्यति। आदौ पणिन् इति शब्दस्य रूपसिद्धिः, तेन पणि इति पदं साधनीयं भविष्यति। तदनन्तरं पाणिनः, तदनन्तरं पाणिनिः, तदनन्तरं पाणिनीय, तदनन्तरं पुनः तत्र प्रत्ययस्य लुकि सति नाम तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः विहितः भवति तस्य प्रत्ययस्य लुकि सति पाणिनीयः पाणिनीया इति रूपद्वयं सर्वान्ते साधनीयं भविष्यति इति कश्चन पाणिनीय इति शब्द विषयम् आदाय तत्र अस्माभिः यः विचारः आरब्धः वर्तते, अपि च पाणिनीय इति शब्दस्य यात्रा या आरब्धा वर्तते तस्याः यात्रायाः कश्चन एव आरम्भः गते पाठे अस्माभिः कृतः। तत्र नाम तत्र सर्वादौ तावत् अस्माभिः पाणिनिशब्दस्य व्युत्पत्तेः आरम्भः कृतः। नाम पाणिनिशब्दः कथं सिद्ध्यति इति व्युत्पत्तिः आरब्धा। तत्र तदेव प्रोक्तशब्देन प्रोक्तार्थप्रत्ययः नैव क्षन्तव्यः। तत्र व्याख्यायाम् अस्माभिः तस्य व्युत्पत्तेः कश्चन विशिष्टः प्रकारः तत्र पठितः। तत्र पणनं पणः इति पठितं। नाम पणः नाम स्तुतिः। तत्र पण इति धातोः हलश्च इत्यनेन प्राप्तः यः घञ् तस्य घञः अर्थे अथवा घञर्थे अस्माभिः कप् प्रत्ययस्य अपि विधानं पठितम्। अतः क इति प्रत्ययः भवति, तस्य अ अवशिष्यते, ककारस्य तु इति संज्ञा भवति। अतः पण क इत्यवस्थायां मेलनेन क इति सः कृतप्रत्ययः इति कृत्वा कृदन्तत्वात् प्रातिपदिकसंज्ञा भवति। अतः पणः इति रूपं सिद्ध्यति। तर्हि पणः नाम पणनं भवति, अर्थात् स्तुतिः इति अर्थः भवति कस्य पणः इत्यस्य। ततः तत्र अग्रे उच्यते यत् नाम पणः अस्य अस्ति इति इत्यस्मिन् अर्थे अत इनिठनौ इत्यनेन तत्र इनि प्रत्ययः अपि अस्माभिः कृतः। पणिन् इति रूपं साधितं। पण इन् भत्वा तणकारोत्तरवर्तिनः अकारस्य लोपः पण इन् पणिन् इति रूपं साधितं। पणि इति रूपं सिद्धं। सम्यक्। एतावत् साधयित्वा अस्माभिः गतपाठस्य उपसंहरणं कृतमासीत्। तत्र गतपाठे व्याख्यायाः अन्तिमा पङ्क्तिः च इत्थम् अस्माभिः पठिता आसीत्। पणीति अत इनिठनौ इति मत्वर्थे इनिः इति।
इतः अग्रे अस्माभिः अग्रे व्याख्या पठनीया वर्तते, मूलस्य च समन्वयनं कर्तव्यं वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः, एवञ्च 12 पाठः एषः गतपाठः अस्माकम् आसीत्। इदानीं 13 पाठः अस्य रक्ताद्यर्थकप्रकरणस्य आरब्धः भवति। अतः अस्मिन् 13 पाठे इदानीं वयं व्याख्याम् अग्रे अनुसरामः, मूलम् अपि आलोडयन्तः। तत्र उच्यते, पश्यन्तु किमुच्यते चेत् तस्येति, मूले पश्यन्तु, तत्र उक्तमस्ति तस्य गोत्रापत्यं पाणिनः इति। कस्य गोत्रापत्यं? पणीयः वर्तते, पणिनः गोत्रापत्यं पाणिनः वर्तते। अत्रापि एकैकस्य अंशस्य अस्माभिः बुद्धौ स्थापनं कर्तव्यं, तेन स्पष्टता भवेत्। आम्, तर्हि पणिनः गोत्रापत्ये तस्यापत्यम् इत्यणि पाणिनिरिति रूपम् इत्यर्थः। पाणिना इति रूपं साध्यते, नाम पाणिनः इति साधनीयं। कथं? पणिन् इति नकारान्तः शब्दः, तस्मात् कः प्रत्ययः? अणप्रत्ययः। केन सूत्रेण? तस्यापत्यम् इत्यनेन सूत्रेण। कस्मिन् अर्थे? गोत्रापत्यार्थे। किञ्च नाम गोत्रम्? अपत्यं, पौत्रप्रभृतिगोत्रम् इत्यनेन सूत्रेण यद्गोत्रम् उच्यते तद् अत्र गोत्रं गृह्यते। समीचीनम्। अग्रे उच्यते ततः अणः अपत्यत्वात् तस्मिन् परे, क्षन्तव्यम्, अत्र अणः इत्युच्यते। ततः अणः, अत्र अणः, अत्र अणः अपत्यत्वात् तस्मिन् परे, अण अत्र अपत्यार्थे विहितः वर्तते, अर्थात् गोत्रापत्यार्थे विहितः वर्तते। अतः तस्मिन् परे इनण्यनपत्ये, इन् अणि अनपत्ये इति प्रकृतिभावात् टिलोपे प्राप्ते इति। प्रकृतिभावाभावात् टिलोपे प्राप्ते नाम स्थितिः अस्ति खलु का? पणिन् अण आदिवृद्धि, पाणिन् अ इति। तत्र नस्तद्धिते इत्यनेन टिलोपः प्राप्यते। पणिनः गोत्रापत्यं कः अपेक्षितः अस्ति? पाणिनः इति अपेक्षितः वर्तते, परन्तु तत्र पाणिनः इत्यस्य रूपस्य सिद्धिः भवितुं नार्हति। कुतः? नस्तद्धिते इत्यनेन टिलोपः भवति खलु, अतः। परन्तु तत्र नस्तद्धिते इत्यस्य बाधनाय एकं सूत्रम् अस्माभिः पठितं, किम्? इनण्यनपत्ये इति। इन्नन्तं यद् भवति तस्मात् अणि परतः टेः लोपः न भवति, अपि तु प्रकृतिभावः भवति। परन्तु तत्र एकः विषयः अस्ति, नाम अनपत्यार्थकः अण एव परतः स्यात्। प्रकृते तु अस्माभिः यः अणविहितः वर्तते सः अण अनपत्यार्थः नास्ति, सः अण तु अपत्यार्थः वर्तते। अतः इनण्यनपत्ये इत्यनेन प्रकृते प्रकृतिभावः भवितुं नार्हति, अर्थात् अतः टिलोपेन प्राप्तव्यं। तदेव उच्यते अत्र इनण्यनपत्ये इति। प्रकृतिभावाभावात् नाम प्रकृतिभावस्य अभावः भवति। कुतः? यतः तस्य अत्र प्रवृत्तिः नास्ति। कुतः? यतः अत्र अपत्यार्थे अणविहितः वर्तते। इनण्यनपत्ये इत्यनेन यदि प्रकृतिभावः कर्तव्यः तर्हि अनपत्यार्थकः एव अण अपेक्षितः, नाम तत्र यः अणविहितः सः अपत्यार्थे न स्यात् इति। अतः तदेव उक्तवान् टिलोपा न प्रकृतिभावाभावात् टिलोपे प्राप्ते। तर्हि प्रकृतिभावस्य अभावः भवति, प्रकृतिभावः अत्र भवितुं नार्हति। अतः प्रकृतिभावः यदि न भवति तर्हि नस्तद्धिते इति सूत्रं सावकाशम् अस्ति, तस्य तु अवकाशः अत्र अस्ति एव। तेन तर्हि यदि पणिन् अण इत्यवस्थायाम् अथवा पाणिन् अ इत्यवस्थायाम् इन् इत्यस्य लोपः यदि क्रियेत तर्हि किम् अवशिष्यते? पणिन् इत्यस्मात् इन् इति बहिः कृतश्चेत् तर्हि पण इत्येव अवशिष्यते। तर्हि पण इत्यस्मात् तत्र नाम अणि सति नाम आदिवृद्धिः अपि पाण इत्येव लप्स्यते। अपेक्षितः कः? पाणिनः इति अपेक्षितः।
अपि च पाणिनः एषः प्रयोगः कुतः अपेक्षितः? अस्माभिः पाणिनीयम् अधीते वेत्ति वा यः सः पाणिनीयः इति एतावत् पर्यन्तम् अस्माभिः यात्रा कर्तव्या वर्तते। सा च यात्रा पणधातोः आरभ्य आरब्धा भवति, पणधातोः सकाशात् आरब्धा भवति। अतः तावान् विषयः अस्माभिः पठनीयः वर्तते। अतः तत्र क्रमशः यानि यानि रूपाणि मध्ये लभ्यन्ते तानि तानि रूपाणि द्रष्टव्यानि वर्तन्ते। तर्हि पणधातोः अस्माभिः आरम्भः कृतः, ततः कप्रत्ययं कृत्वा पणशब्दः निर्मितः। पुनः पणः अस्य अस्ति इति पणिन् नाम पणः नाम स्तुतिः, पणिन् इति शब्दः साधितः। पणी कश्चन वर्तते, तस्य पणिनः यः भवति नाम तत्र तस्य पणिनः गोत्रापत्यम् इत्यस्मिन् अर्थे अणिसति अधुना अस्माकं पुरतः समस्या आगता वर्तते। नाम वयम् इदानीं नस्तद्धिते इत्यनेन प्राप्यमाणः यः टिलोपः वर्तते तस्य निवारणं कथं वा कुर्याम इति चेत् तस्य निवारणं यदि कर्तव्यं तर्हि तत्र कथयति अग्रे सूत्रारम्भः क्रियते। नाम तन्निवारणार्थं तत्र सूत्रम् उच्यते। तदर्थं द्वितीयाध्यायस्य चतुर्थः पादः तत्र प्रविश्यते। गाथि विदथि केशि गणिपणिनश्च इति अस्ति अग्रिमं सूत्रम्। अत्र इदं सूत्रं तावत् षष्ठाध्यायस्य चतुर्थपादस्य 65-तमं सूत्रं भवति। तत्र गाथि विदथि केशि गणिपणिनः इति एकं पदं भवति। तत्र प्रथमाविभक्तेः बहुवचनं भवति। च इति तत्र अव्ययपदं भवति। तत्र गाथी च नाम विग्रहः इत्थं क्रियते। गाथी च विदथी च केशी च गणी च पणी च। गाथि विदथि केशि गणिपणिनः एवं खलु। सर्वेपि नकारान्ताः शब्दाः सन्ति एते। तेषाम् इतरेतरयोगद्वन्द्वः अत्र भवति। नाम एतेषां शब्दानां विभक्तिस्तु प्रथमा एव, प्रथमाविभक्तेः बहुवचनं भवति इति। एतत् सूत्रं प्रति प्रकृत्यैकाच् इत्यस्मात् प्रकृत्या इति अनुवर्तते। इनण्यनपत्य इत्यस्मात् इन् अपि च तस्मादेव सूत्रात् इनण्यनपत्ये इत्यस्मादेव सूत्रात् अणि इत्यस्य च अनुवर्तनं भवति। सम्यक् किं कथयति व्याख्याता तद्द्रष्टव्यं। तदेव इनण्यनपत्ये इत्यतः अणि इत्यनुवर्तते। प्रकृत्यैकाच् इत्यतः प्रकृत्या इति च तदाह एते अणि प्रकृत्या स्युः इति। नाम एते के अस्मिन् सूत्रे ये पठिताः वर्तन्ते ते। अणि परतः नाम अण यदा परतः भवति तदा प्रकृत्या नाम प्रकृतिभावः एतेषां भवति इति। के तत्र कथयति व्याख्याता। गाथिन् विदथिन् केशिन् गणिन् पणिन् एते इत्यर्थः। कथ्यते अपत्ये अणि प्रकृतिभावार्थम् इदम्। नाम अपत्ये अणि इनण्यनपत्ये इत्यनेन तु अनपत्ये अणि उच्यते प्रकृतिभावः, परन्तु एतेन अपत्ये अणि नाम अपत्यार्थे विहिते अणि प्रत्यये परतः अपि एतेषां प्रकृतिभावः भवतु इति एतदर्थम् इदं सूत्रम् इत्यर्थः। आम्, तर्हि कस्यां स्थितौ वयं स्मः? पाणिन् अण इत्यवस्थायां स्मः।
पाणिन् अण् इत्यत्र नस्तद्धिते इत्यनेन यः टिलोपः प्राप्तः सः टिलोपः न भवति। अतः मूले कथयति किं पश्यन्तु। इति टिलोपो न नाम गाथि विदधि गणिपणिनश्च इत्यनेन सूत्रेण टिलोपः अत्र न भवति इति। क्व पणिन् पाणिन् अतः मेलनेन पाणिन इति रूपं सिद्ध्यति। सुप्रत्ययः सस्य ऋत्वविसर्गः सति पाणिनः इति प्रयोगः लभ्यते। तर्हि एतावता यः शब्दः लब्धः पाणिनः तस्य अर्थः कः? अर्थात् पणिनः गोत्रापत्यम् इति। गोत्रञ्च अपत्यं पौत्रप्रभृति गोत्रम् इति। तर्हि पाणिनः इति शब्दः एतावता सिद्धः। अस्य सूत्रस्य अन्यानि उदाहरणानि अपि तत्र प्रकरणान्तरे कदाचित् कथयेत् एषः, परन्तु सद्यः वयम् एकवारं तानि उदाहरणानि स्मरामः। तत्र अन्यानि उदाहरणानि एवं भवन्ति। गाथिनः अपत्यं गाथिनः इति भवति, तत्र इन् इत्यस्य लोपः न भवति। विदथिनः अपत्यं वैदथिनः, एवं कैशिनः, केशिन् इत्यस्मात् कैशिनः, ततः नाम केशिनः अपत्यं कैशिनः। गणिनः अपत्यं गाणिनः, पणिनः अपत्यं पाणिनः, यदस्माभिः प्रकृते साध्यमानम् अस्ति तत्। एवं किल। ततः च अग्रे कथयति ततो यून्यपत्य इति। मूले पश्यन्तु, ततो यून्यपत्ये इय नाम तदेव पणीयः वर्तते तस्य युवापत्यं कः? पाणिनिः इत्यर्थः। अर्थात् पणिनः पौत्रः कः? पाणिनः। तस्य युवापत्यं नाम पाणिनस्यापि पुत्रः कः? पाणिनिः। एवं खलु। पणिनः पुत्रः पाणिनः इत्येव। पणिनः गोत्रापत्यमपि पाणिनः, नाम पणिनः अपत्यं पाणिनः, पणिनः गोत्रापत्यम् अपि पाणिनः, एको गोत्रे इति नियमः ज्ञायते किल। पणिनः युवापत्यं पाणिनिः। कुतः तत्र इय इति प्रत्ययः भवति इति। तदेव कथयति व्याख्याता, मूलप्रकृतिः पणी इति। नाम पणी इत्यत्रापि पणिन् इति यः शब्दः भवति सः इति। तदपेक्षया चतुर्थे अपत्ये, नाम तस्य चतुर्थम् अपत्यं यदि अपेक्षितं तदेव खलु युवापत्यम् इत्युच्यते। अपत्यं पौत्र नैव, तद् किमस्ति, जीवति तु वंशे युवा इति खलु उच्यते। अतः उच्यते तत्र तदपेक्षया चतुर्थे अपत्ये यूनि विवक्षिते। पाणिनशब्दात् गोत्र अणन्तात्, नाम अण् प्रत्ययः यः वर्तते, अण् प्रत्ययान्तः यः शब्दः तत्र दृश्यते गोत्रान्तः पाणिन इति, तस्मात् अत इञ्, नाम सा अकारान्तः वर्तते अतः कृत्वा अत इञ् इति अस्माभिः सूत्रं पठितं पूर्वम्। अत इञ् इति पाणिनिः इति रूपम् इत्यर्थः। सम्यक् एवं किल। गोत्रान्तादेव युवसंज्ञकः प्रत्ययः भवति इति वयं जानीमः। गोत्रात् यूनि अस्त्रियाम् इति पूर्वं पठितम् अस्ति अस्माभिः। नाम युवप्रत्ययः यदि कर्तव्यः विधातव्यः तर्हि सः युवसंज्ञकः प्रत्ययः गोत्रसंज्ञकात् प्रत्ययात् एव भवति इत्यर्थः। समीचीनं। तर्हि पाणिनिः इति रूपं साधितम्। सम्यक्। एतावता पाणिनिः इति सिद्धं। तर्हि पश्यन्तु, घट्टत्रयं जातमिति अहं चिन्तयामि। प्रथमं रूपं पणि, पणः अस्य अस्ति इति पणि। पणिनः गोत्रापत्यं पाणिनः, पाणिनस्य नाम पणिनः युवापत्यं पाणिनिः
तदेव नाम तत्र च गोत्राप्रत्ययान्तादेव युवप्रत्ययार्थकः प्रत्ययः भवति इति च अस्माभिः बुद्धौ स्थापनीयं। सम्यक्। तदनन्तरं पाणिनशब्दस्य अग्रे व्याख्याता कथयन्नस्ति किञ्चन, तदपि बुद्धौ अवधानेन श्रोतव्यं। पाणिनिः एतावत्तु साधितं, तत्र कश्चन विचारः। पाणिनशब्दस्य अनन्तरापत्यप्रत्ययान्तत्वे तु पाणिनशब्दस्य अनन्तरापत्यप्रत्ययान्तत्वं यदि विवक्षणीयं तर्हि तु ततः अनन्तरापत्ये मूलप्रकृतिपण्यपेक्षया तृतीये गोत्रापत्ये इयन संभवति इति। समीचीनम्। अवगम्यते खलु कः विचारः उच्यमानः अस्ति? पुनः पश्यन्तु पङ्क्तिं। पाणिनशब्दः यः अस्ति तथा कथयति, तस्य अनन्तरापत्यप्रत्ययान्ते नाम पाणिनः यः वर्तते तस्य अपत्यं प्रत्ययान्तत्वे तु ततः अनन्तरापत्ये एवं खलु मूलप्रकृतिपण्यपेक्षया नाम मूलप्रकृतिः या वर्तते पण्यपेक्षया न पणिन् इति ततः यदि गणनां कुर्मः तृतीये गोत्रापत्ये नाम तृतीयं यद् गोत्रापत्यं वर्तते नाम तस्य तृतीयम् अपत्यस्य अपत्यम् इत्यर्थः। तादृशे गोत्रापत्ये इयन सम्भवति नाम इय प्रत्ययो न भवति। कुतः? एको गोत्रे इति नियमात्। एवं खलु नाम गोत्रे एकः एव प्रत्ययः भवति इति। सम्यक्। अतः प्रकृते किं कर्तव्यं नाम अभिप्रायः कः? प्रकृते पणिनः गोत्रापत्यं पाणिन इति शब्दः साधनीयः। तस्मात् पाणिन इति शब्दात् तत्र युवापत्यार्थकः प्रत्ययः कर्तव्यः इय इति। एवं क्रमेण शास्त्रीयक्रमेण उक्तेन आगन्तव्यम्। अर्थात् उक्तेन शास्त्रीयक्रमेण अत्र प्रवेष्टव्यं रूपसिद्धौ इति पठितं विषयमपि स्मारयन्नस्ति व्याख्याता। अग्रे कथयति, नापि मूलप्रकृत्यपेक्षया चतुर्थापत्ये यूनि। मूलप्रकृतिः का? पणिन्। ततः चतुर्थापत्यम् अपेक्षितं। यतः चतुर्थे स्थाने यद् अपत्यं तदेव युवसंज्ञकं भवति खलु। जीवति तु वंशे युवा। चतुर्थापत्ये यूनि पणिनशब्दात् उच्यते पाणिनशब्दात् अनन्तरापत्यप्रत्ययान्तात् इय सम्भवति इति खलु। मूलप्रकृतेः अपेक्षायै तत्र चतुर्थापत्यं तत्र युव संज्ञां भजते। एवं किल? तर्हि तत्र उच्यते चतुर्थापत्ये यूनि नाम सः यदि वक्तव्यः चतुर्थापत्यभूतः युवा यदि वक्तव्यः तर्हि कथयति पाणिनशब्दात् अनन्तरापत्यप्रत्ययान्तात् इय सम्भवति। नाम पाणिन् इति शब्दः यः साधितः अस्माभिः तस्मात् अनन्तरापत्यार्थे तत्र इय प्रत्ययः भवति इति न वक्तुं शक्नुमः। कुतः? तत्र उच्यते गोत्राद्यून्यस्त्रियाम् इति यून्यपत्ये नाम गोत्राद्यून्यस्त्रियाम् इति नियमानुसारं यून्यपत्ये नाम युवापत्यः यदि विवक्षितः तर्हि उच्यते गोत्रप्रत्ययान्ताद् एव अपत्यप्रत्ययनियमात्। नाम गोत्रप्रत्ययान्तः यः भवति तस्मादेव अपत्यार्थकप्रत्ययोऽपि भवति इति। समीचीनं। नाम मूलप्रकृतिः या वर्तते पणिन् तस्य चतुर्थापत्यं यदि विवक्षणीयं तर्हि तत्र पाणिनशब्दः यः वर्तते अनन्तरापत्यप्रत्ययान्तः द्वितीयस्थाने अपि पाणिनशब्दः एव खलु सिद्ध्यति। तस्मात् अत्र इय प्रत्ययः न कर्तुं शक्यते। एवं खलु। अत्र गोत्राप्रत्यये आदौ अणप्रत्ययः विधातव्यः। तदङ्गीकुर्मः यद् द्विवचने अपि अण एव क्षन्तव्यः। द्वितीयम् अपत्यं वक्तुमपि अनन्तरापत्यं वक्तुमपि अण एव भवति।
गोत्रापत्यं वक्तुमपि अण एव भवति प्रकृते। कुतः? एको गोत्रे इति नियमात्। परन्तु गोत्राप्रत्ययान्तादेव प्रकृते इयं भवति, न तु अनन्तराप्रत्ययात् अनन्तरापत्यप्रत्ययान्तात् इयं भवति इति स्पष्टता क्रियमाणा वर्तते। इमाः स्पष्टताः अस्माभिः सर्वाः अपि पूर्वं कृताः वर्तन्ते, स्मारयन् अस्ति तावदेव। नाम मूले यः क्रमः उक्तः अस्ति ग्रन्थकारेण, तस्य क्रमस्य स्पष्टीकरणं कुर्वन् अस्ति। भवद्भिः एते विषयाः पूर्वं पठिताः सन्ति, अतः एव मूले तत्र किम् उक्तं? मणिनः गोत्रापत्यं पाणिनः तस्य, तर्हि तस्मादेव युवापत्यं, नाम पाणिनः युवापत्यम् इत्यस्मिन् अर्थे गोत्रान्तादेव युवापत्यार्थकः प्रत्ययः इयं भवति इति, न तु अनन्तरापत्यप्रत्ययान्तात् इति स्पष्टीकुर्वन् अस्ति। एवं खलु? अतः कथयति अग्रे, अतः गोत्रान् प्रत्ययान्तात्, नाम गोत्रार्थे यः गोत्रापत्यार्थे यः अणप्रत्ययः उक्तः अस्ति, तदन्तात् तादृशान्तात् पाणिनशब्दात् यूनि, नाम युवापत्यार्थे कस्य युवापत्यः? पणिनः युवापत्यः, युवापत्यं कथयति यूनि इयप्रत्ययः इत्युक्तम् इति बोध्यम्। अतः पाणिनशब्दात् एतदर्थमेव तत्र इयप्रत्ययः युवापत्यार्थकः उक्तः। सः कश्चन शास्त्रीयः क्रमः अस्माभिः पूर्वं पठितः वर्तते। यतः वयं जानीमः गोत्रादेव युवापत्यार्थकः प्रत्ययः भवति गोत्राद्यून्यस्त्रियाम् इति नियमानुसारेण। समीचीनम् इति पाणिनिः इति शब्दविषये, नाम नूतनं किमपि नोक्तं, पूर्वं पठिताः एव नियमाः स्मारिताः। एवमेव अस्ति। अत्र अग्रे भवन्तः विशिष्टं विचारं पठितुं गच्छन्तः सन्ति। पाणिनीयः इति प्रयोगः साधनीयः वर्तते। अतः तत्र के विचाराः अस्माभिः पूर्वं पठिताः सन्ति, येषां विनियोगः अधुना जायमानः वर्तते, तत् स्मारयन् व्याख्याता अग्रे गच्छन्नस्ति। तावदेव, अन्यः विशेषः नास्ति। एते विचाराः पूर्वं पठिताः वर्तन्ते। समीचीनम्। अग्रे कथयति, अत्र इयः लुकम् आशङ्कितुमाह इति। एवं किल? तत्र यः पाणिनि इत्यस्मिन् शब्दे यः इय इति वर्तते खलु, तस्य लुकः शङ्कां कुर्वन्, नाम लुकः शङ्कामपि कुर्वन् अस्ति, शङ्काव्याजेन एकं सूत्रमपि बोधयन् अस्ति। एषा तु शैली अस्ति एव ग्रन्थकारस्य अस्य। आरम्भात् वयं पश्यन्तः स्मः। नाम तस्य सूत्रस्य तत्र अपेक्षा नास्ति, तथापि तस्य सूत्रस्य तत्र शङ्कां कृत्वा शङ्काव्याजेन एव तत् सूत्रं बोधयति ग्रन्थकारः। एवं खलु? अतः तत्र उच्यते सूत्रमस्ति अग्रे। अग्रिमं सूत्रं किमर्थं? पाणिनि इत्यत्र यः इय विहितः अस्माभिः युवापत्यार्थकः, तस्य लुक् स्यात् एतेन सूत्रेण। यद् अग्रिमं सूत्रम् अस्ति, शङ्क्यते तावदेव, निवृत्तिः तु करिष्यते, लुक् न भवति इत्येव अग्रे वक्ष्यते। तर्हि तदर्थं सूत्रम् उच्यते। तदर्थं द्वितीयाध्यायः इदानीम् अस्माभिः गम्यते। तत्रापि चतुर्थः पादः भवति। तत्रापि 58 सूत्रं तद्भवति। तस्मिन् पादे यद् लुक् प्रकरणम् उक्तं, तस्य आद्यं सूत्रमिदं भवति। ततः अग्रिमाणि सूत्राणि प्रायशः अस्माभिः पठितानि। तदेकं सूत्रं नैतावता पठितं, तद् अधुना पठ्यते। किमुच्यते? ण्यक्षत्र्यार्षैतो यूनिलुगण्योः इति अस्माभिः असकृतश्रुतम् इदं सूत्रं। यतः इतः अग्रे पैलादिभ्यश्च इयः प्राचां न तौल्वलिभ्यः तद्राजस् इत्यादीनि सूत्राणि यानि पठितानि,
तेषु सूत्रेषु अस्मादेव सूत्रात् लुक् इति शब्दस्य अनुवर्तनं भवति स्म। अन्येषामपि अपेक्षितानां पदानाम् अनुवर्तनं भवति स्म। अतः परिचितम् इदं सूत्रम्। पदच्छेदः ण्यक्षत्रियार्षैतः इति पञ्चमी विभक्तेः एकवचनं भवति अस्मिन् पदे। द्वितीयं पदं भवति यूनि। युवन् इत्यस्य शब्दस्य सप्तमी विभक्तेः एकवचनं किं यूनि। तदनन्तरं लुक् इति प्रथमान्तं पदं भवति। तदनन्तरम् अण्योः अण च इञ च अण्यौ तयोः अण्योः इति षष्ठी विभक्तेः द्विवचनान्तं रूपं भवति। सम्यक्। तत्र इदानीम् अणक्षत्रियार्षैतः इत्यस्य विग्रहः द्रष्टव्यः। कथं विग्रहः? आदौ तत्र एवं रीत्या विग्रहः ण्यश्च क्षत्रियश्च आर्षश्च ञिच्च ण्यक्षत्रियार्षैत् ण्यक्षत्रियार्षैत् ण्यक्षत्रियार्षञित् इति ण्यश्च क्षत्रियश्च आर्षश्च ञित् च ण्यक्षत्रियार्षञित्। एवं खलु प्रकृते समाहारद्वन्द्वः वक्तव्यः। तत्रापि अन्ते अन्तिमं यत् अस्मिन् समस्तपदे अन्तिमं यत् पदम् अस्माभिः दृष्टं ञित् तत्रापि समासः विग्रहः ज्ञेयः। बहुव्रीहि समासः तत्र भवति। ञ इत् यस्य सः ञित् इति। अतः तत्र णक्षत्रियार्षैतः एवं रीत्या पञ्चमी विभक्तेः एकवचनम् अस्मिन् पदे अस्माभिः साधितम्। अर्थात् अस्मिन् पदे आहत्य तत्र बहुव्रीहिगर्भसमाहारद्वन्द्वः भवति इति ज्ञातव्यम्। अण्योः इत्यत्र अण च इञ च अण्यौ तयोः अण्योः इति उक्तमेव। किं किम् अत्र अनुवर्तते इति द्रष्टव्यम्। इति चेत् प्रकृते किमपि नानुवर्तते, अस्मिन् सूत्रे एव सूत्रार्थः सन्निहितः वर्तते। अतः आगच्छन्तु किं कथयति अधुना व्याख्याता। कथयति ण्यक्षत्रियार्ष अग्रे कथयति ण्यादयः सर्वे गोत्रप्रत्ययाः एव गृह्यन्ते इति। नाम एते गोत्रप्रत्ययाः एव गृह्यन्ते। के ण्यादयः? कुतः कथयति? गोत्राद्यूनि इति। एवं किल? नाम गोत्रादेव तत्र युवसंज्ञकाः प्रत्ययाः भवन्ति इति। यूनि इत्यत्र च सप्तमी वर्तते। सम्यक्। नाम अत्र परिगणिताः सर्वेपि ण्यादयः ते गोत्रप्रत्ययाः एव ग्राह्याः। अस्तु, उदाहरणे स्पष्टीभविष्यति इतोपि। अग्रे कथयति तदाह गोत्रप्रत्ययान्तात् इति। मूले पश्यन्तु, समग्रं सूत्रार्थं पश्यन्तु। ण्यप्रत्ययान्तात् क्षत्रियगोत्रप्रत्ययान्तात् अपि च ऋष्यभिधायिनः गोत्रप्रत्ययान्तात् ञितश्च परयोः ञितश्च परयोः युवाभिधायिनोः अण्योः लुक् स्यात्। एवं खलु? नाम एषः अण् एषः इञ कस्मिन् अर्थे विहितः स्यात्? युवापत्यार्थे विहितः स्यात्। युवापत्यार्थकः प्रत्ययः सर्वदापि कस्मात् भवति? नाम कीदृश्याः प्रकृतेः भवति इति चेत् गोत्रप्रत्ययान्ता या प्रकृतिः भवति तस्याः एव युवसंज्ञकाः प्रत्ययाः भवन्ति इति गोत्राद्यून्यस्त्रियाम् इत्यनेन उच्यते। तेन
एतादृशः अर्थः लभ्यते। कः नाम ण्यप्रत्ययान्तात् क्षत्रियगोत्रप्रत्ययान्तात्, ण्यप्रत्ययः यस्य अन्ते अस्ति तस्मात्, एवं खलु, सोऽपि गोत्रप्रत्ययान्तः एव, अपि च क्षत्रियगोत्रप्रत्ययान्तात् नाम क्षत्रियार्थे यः गोत्रप्रत्ययः विहितः वर्तते तस्मात्, अपि च ऋष्यन् किमुक्तं, ऋष्यभिधायिनः गोत्रप्रत्ययान्तात् नाम तत्र ऋष्यर्थे यः गोत्रप्रत्ययः यः विहितः वर्तते, अपि च तादृशः प्रत्ययः यः ञित् भवति, ञ इति यस्य सः ञित् भवति, ञितश्च परयोः, सोऽपि ञित् प्रत्ययोऽपि अत्र गोत्रप्रत्ययः एव विवक्षणीयः। अतः एव तत्र आदौ एव व्याख्यात्रा स्पष्टतया उक्तं, किं पश्यन्तु, ण्या सर्वेपि नाम क्षत्रियार्षैत् एते ये केऽपि अत्र उक्ताः ते सर्वेपि गोत्रप्रत्ययान्ताः एव, यत् गोत्रप्रत्ययान्तादेव युवापत्यार्थकः प्रत्ययः सम्भवति, नान्यथा। एवं किल। अतः तत्र किमुक्तं सूत्रार्थे, ञितश्च परयोः युवाभिधायिनोः नाम युवापत्यार्थकौ यौ अणियौ भवतः, तस्मिन् प्रयोगे अण्, तस्मिन् प्रयोगे यः इञ युवापत्यार्थके यः विहितः वर्तते, तयोः नाम तस्य अणः तस्य इञः च लुक् स्यात्, लुक् भवति इत्यर्थः। समीचीनम् इति सूत्रस्य अर्थः भवति। इदानीं तत्र आदौ अस्य सूत्रस्य सर्वाणि उदाहरणानि प्रस्तौति ग्रन्थकारः। उदाहरणानि प्रदाय ततः परम् एषः पाणिनिः इत्यत्रापि याम् आशङ्काम् आरब्धवान् अस्ति, नाम अत्रापि इञः लुक् स्यात्, यथा अणियोः लुक् क्रियते एतेन, तत्रापि गोत्रापत्ये विहितयोः अणियोः लुक् क्रियते, एवं खलु। पाणिनिः इत्यत्र अपि अस्माभिः गोत्रान्तादेव इञ प्रत्ययः कृतः वर्तते। सः कदाचित् एषु एव अर्थेषु विहितः अस्ति। ण्यांतं तु नास्ति, पाणिनशब्दः ण्यांतस्तु नास्ति, अर्थात् ण्यप्रत्ययस्तु नास्ति, परन्तु अवश्यं सः क्षत्रियवाचकः वा ऋषिवाचकः वा, आर्ष इत्यपि विषयः उक्तः खलु, तत्र आर्ष इत्यनेन वाचकत्वम् अवगम्यते। अतः क्षत्रियवाचकस्तु न, परन्तु ऋषिवाचकत्वं तस्य कदाचित् अस्ति इति कृत्वा एतेन सूत्रेण तस्मात् गोत्रप्रत्ययान्तात् विहितस्य इञः लुक् स्यात् इति पश्चात् वक्ष्यते। परन्तु अस्माभिः आदौ अत्र अस्य सूत्रस्य सर्वाणि अपि उदाहरणानि द्रष्टव्यानि वर्तन्ते। ततः परमेव तत्र पाणिनिः इत्यत्र एतेन लुकः प्राप्तिः अपि शङ्कनीया, पुनः युक्त्या तस्य लुकः निवारणम् अपि अस्माभिः करिष्यते। समीचीनम्। तदर्थम् उदाहरणानि प्रस्तौति व्याख्याता। पश्यन्तु, ण्यप्रत्ययस्य उदाहरति इति कथयति, नाम ण्यप्रत्ययस्य विषये उदाहरणं प्रस्तौति। किं कौरव्य इति तत्र उच्यते, कुरोः गोत्रापत्यं कौरव्यः इति, एवं किल। तत्र उच्यते कुर्वादिभ्यो ण्यः इत्यनेन सूत्रेण तत्र कुरुशब्दात् गोत्रापत्यार्थे ण्यप्रत्ययः विधीयते। सूत्रं पठितमस्ति अस्माभिः, उदाहरणानि अपि पठितानि सन्ति। अतः कुरु ण्य गुणः, कुरो ण्य, ण्य इत्यस्य य अवशिष्यते, आदिवृद्धि कौरो य, अवादेश कौरव य कौरव्या इति भवति इति अस्माभिः पूर्वमपि रूपसिद्धिः कृता वर्तते। अग्रे कथयति, कौरव्यस्य अपत्यं युवा इत्यर्थे अत इञ इति।
कौरव्यस्य अपत्यं युवा नाम तस्य पुत्रः यः वर्तते तस्मिन् अर्थे नाम युवापत्यं सामान्यापत्यं न युवापत्यम् इति इत्यस्मिन् अर्थे अत इञ नाम अत इञ इत्यनेन सूत्रेण इञ प्रत्ययः भवति। का स्थितिः जायते? कौरव्य इञ इति। यथा गोत्रान्तादेव युव संज्ञकः प्रत्ययः भवति इति वयं जानीमः। तत्र कथयति तस्य अनेन लुक् नाम तस्य इञः अनेन अनेन केन? ण्यक्षत्रियार्षयितो यूनि लुगणियोः। सम्यक् इति ण्यप्रत्ययान्तस्य उदाहरणं प्रदत्तम्। क्षत्रियप्रत्ययस्य उदाहरति इति नाम ण्यप्रत्ययस्य विषये उदाहृतम्। इदं क्षत्रिय प्रत्ययः क्षत्रियार्थे यः प्रत्ययः विधीयते तद्विषये उदाह्रियते। किं? श्वाफल्क् इति मूले पश्यन्तु। ततः अपि पूर्वं मूले किमुक्तं? कौरव्यः पिता कौरव्यः पुत्रः, अर्थात् कुरोः गोत्रापत्यं कौरव्यः, तस्य पुत्रः अपि कौरव्यः एव इति। अर्थात् कुरोः गोत्रापत्यं कौरव्यः भवति, युवापत्यम् अपि कौरव्यः एव भवति इत्यर्थः। एतादृशाः अपि प्रयोगाः पूर्वं पठिताः सन्ति। अस्तु, अग्रे श्वाफल्क् इति मूले उक्तं खलु। श्वाफल्कः पिता श्वाफल्कः पुत्रः इति। तत्र उच्यते व्याख्यात्रा श्वफल्कस्य गोत्रापत्यं श्वाफल्कः इति। तत्र कथयति ऋष्यन्धक इत्यण नाम ऋष्यन्धकवृष्णिगुरुभ्यश्च इत्यनेन अण इति प्रत्ययः भवति। सम्यक्। कः शब्दः सिद्धः भवति? श्वाफल्क इति। आदिवृद्ध्यादिकं कृत्वा अलोपादिकं कृत्वा इत्यर्थः। ततः कथयति श्वाफल्कस्य अपत्यं युवा इत्यर्थे अत इञ। समीचीनम्। अदन्तः खलु शब्दः सम्पन्नः। गोत्रापत्यान्तादेव च इञ तत्र भवति, अतः इञ प्रत्ययः विहितः। अतः तस्य अनेन लुक् केन? अणिक्षत्रियार्षयितो यूनिर्गुणियोः अनेन लुक् भवति। अतः श्वफल्कस्य गोत्रापत्यमपि श्वाफल्क एव, श्वफल्कस्य युवापत्यमपि श्वाफल्क एव। अर्थात् श्वाफल्कः पिता चेत् तर्हि तस्य पुत्रोऽपि श्वाफल्क एव। नाम श्वफल्कस्य पौत्रः श्वाफल्कः चेत् तस्य पुत्रोऽपि श्वाफल्क एव इत्यर्थः। सम्यक्। एवम् अग्रे कथयति। नाम श्वाफल्क इति कश्चन एतद् अन्धकवंशीयः वा ऋष्यन्धकवृष्णिकुरुभ्यश्च, आम्, अन्धकवंशीयः कश्चन। अतः तत्र इञ इति प्रत्ययः उदाहृतः। सम्यक्। यतः एतद् वाचकात् खलु उदाहृतं, तर्हि ऋष्यन्धकवृष्णिकुरुभ्यश्च अथवा कौरवेषु कश्चन स्यात् अथवा तत्र अन्धकेषु कश्चन स्यात्। एवं किल? आमाम्, अन्धकवंशीयः एव एषः। तदस्माभिः ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यत्र अन्धकवंशीयत्वेन अस्य उदाहरणं दृष्टम् आसीत्। ते च क्षत्रियाः स्युः, अतः एव अत्र इञ प्रत्ययः क्षत्रियवाचकः इति उच्यमानः वर्तते। क्षन्तव्यः अण इति प्रत्ययः क्षत्रियार्थे प्रयुज्यमानः वर्तते इत्यर्थः। क्षत्रियवाचकः न, परन्तु क्षत्रियार्थे इति भवतु। इदानीम् अग्रिमः विषयः कः अस्ति सूत्रे? ण्यांतात् इञः लुकः उदाहरणं दृष्टं, क्षत्रियार्थान्तात् इञः प्रत्ययस्य लुकः उदाहरणं दृष्टम्। इदानीम् आर्ष नाम ऋष्यर्थे विधीयमान्तात् इञः अथवा अणः प्रत्ययस्य लुकः उदाहरणं द्रक्ष्यते। तत्र उच्यते आर्षप्रत्ययस्य उदाहरति इति। वासिष्ठ इति मूले उक्तं किं पश्यन्तु।
वासिष्ठः पिता वासिष्ठः पुत्रः। तत्र कथं विग्रहः इति चेत् कथयति। वसिष्ठस्य गोत्रापत्यं वासिष्ठः ऋष्यण, अर्थात् वसिष्ठ इत्यस्मात् शब्दात् ऋष्यन्धकवृष्णगुरुभ्यश्च इत्यनेन सूत्रेण अण इति प्रत्ययः भवति इत्यर्थः। सम्यक्। अतः वासिष्ठ इति जायते। तत्र उच्यते वासिष्ठस्य अपत्यं युवा इञ। तर्हि वासिष्ठस्य अपत्यं युवा इञ इत्यस्मिन् अर्थे तत्र अत इञ इति इत्यनेन अदन्तत्वात् इञ इति प्रत्ययः प्राप्तः। तस्य अनेन लुकु। अतः पिता वासिष्ठश्चेत् पुत्रोऽपि वासिष्ठ एव। आम्, वासिष्ठस्य प्रपितामहः तु वसिष्ठः। पुनः वासिष्ठस्य पितुः वासिष्ठस्य पितामहः तु वसिष्ठः एव, एवं खलु। वसिष्ठस्य पुत्रः अपि वासिष्ठः। तर्हि पश्यन्तु, वसिष्ठस्य पुत्रः अपि वासिष्ठः, तस्य पौत्रः अपि वासिष्ठः, वसिष्ठस्य प्रपौत्रः अपि वासिष्ठः। प्रपौत्रे अर्थात् युवापत्यार्थे वक्तव्ये तत्र इञ यः आगच्छति तस्य अनेन लुग् भवति इत्यर्थः। सम्यक्। इञत उदाहरति नाम इञत प्रत्ययान्तात् इदानीम् अग्रे उदाह्रियते। किं? तैकायनिः। मूले उच्यते तैकायनिः पिता तैकायनिः पुत्रः। तर्हि व्याख्याता तत्र कथयति तिकस्य गोत्रापत्यं तैकायनिः इति। कुतः पठितं सूत्रम् अस्माभिः? तिकादिभ्यः फिङ् इत्यनेन सूत्रेण तिकादिगणे पठितेभ्यः शब्देभ्यः फिङ् इति प्रत्ययो भवति इत्यर्थः। अतः तिक् भिञ्। आयनादेशः आदिवृद्धिः तैकाय तत्र ककारोत्तरवर्तिनः अकारस्य लोपः तैक आयनि तैकायनि सुप्रत्ययः सस्यऋत्वविसर्गे सति तैकायनिः इति रूपं सिद्ध्यति। समीचीनं। ततः उच्यते तैकायनेः अपत्यं युवा इति। नाम तदेव युवापत्यार्थे तदुच्यते। तस्यापत्यम् इति अण। नाम तैकायनी इति शब्दः यः सिद्धः तस्मात् युवापत्यार्थे तस्यापत्यमित्यनेन अणप्रत्ययः भवति। का स्थितिः जायते? तैकायनि अण। तस्य अनेन लुकु इति उच्यते। केन? ऋष्यक्षत्रिया षञितो ञितः ञित् प्रत्ययान्तात् खलु विहितः एषः कः? अण। युवापत्यार्थकः अणः। अतः तस्य अनेन लुक् भवति। तैकायनि इत्येव शिष्यते। तस्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति तैकायनिः इति रूपं लभ्यते। समीचीनम्। तर्हि अग्रे किम् उच्यते? अग्रे व्याख्याता अग्रिमः विचारः उक्तः, परन्तु ततः पूर्वं मूले कानिचन प्रत्युदाहरणानि वर्तन्ते, तानि द्रष्टव्यानि। किं पृच्छते तत्र मूले तत् पश्यन्तु। एभ्यः किं नाम एभ्यः केभ्यः? अण्यक्षत्रियार्षञितः अण्यक्षत्रियार्षञिभ्यः नाम ण्यांतं भवेत्, क्षत्रियार्थान्तं भवेत्, अथवा आर्षार्थान्तं भवेत्, अथवा ञिदन्तं वा भवेत्। तच्छब्दस्वरूपं यस्मात् अणयोः लुक् कर्तव्यः। युवापत्यार्थकयोः अणयोः यस्मात् लुक् कर्तव्यः। यदि तेभ्यः ये चत्वारः विषयाः परिगणिताः अण्य क्षत्रिय आर्ष ञित्, यदि एतेभ्यः चतुर्भ्यः न विहितः भवति सः अण अथवा इञ युवापत्यार्थकः, तर्हि तु लोपः न भवति इति। नाम युवापत्यार्थकस्य लोपः न भवति इति तत्र उच्यते कौहडः पिता इति। तर्हि तस्य कौहडः पिता ततः इञ कथयति। ततः इञ कौहडिः पुत्रः। अर्थात् कथम् अत्र विग्रहः? कुहुडस्य गोत्रापत्यं पुमान्। मूलशब्दः कः? कुहड इति।
अतः कुहुडस्य गोत्रापत्यं पुमान् इत्यस्मिन् अर्थे कुहड इत्यस्मात् शब्दात् तत्र अणप्रत्ययः भवति गोत्रापत्यार्थे। आदिवृद्धिः अकारलोपः कौहड इति सिद्ध्यति। कौहड सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कौहडः इति लभ्यते। सम्यक्। ततः इञ कौहड इति अणन्तत्वं वर्तते तत्र, ततः इञ प्रत्ययः भवति। कौहड इञ। इञ कस्मिन् अर्थे? युवापत्यार्थे। कौहड इञ। आदिवृद्धिः कौहड डकारोत्तरवर्तिनः अकारस्य लोपः कौहड इ कौहडि सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कौहडिः। अत्र पश्यन्तु, प्रत्ययान्तः यः शब्दः वर्तते कौहड, सः ण्यप्रत्ययान्तता तस्य नास्ति। तत्र विहितः यः अण् सः क्षत्रियार्थे नास्ति। तत्र विहितः यः अण् सः ऋष्यर्थे नास्ति। सः ऋष्यण् नास्ति, क्षत्रियाणपि नास्ति, ऋष्याणपि नास्ति। सः अण् ङित् अपि नास्ति। अतः ये केऽपि तत्र परिगणिता यानि कानि निमित्तानि परिगणितानि तेषु यत्किमपि निमित्तम् अत्र नास्ति इति कृत्वा कौहड इत्यस्मात् गोत्रापत्यार्थे अत इञ इत्यस्मात् सूत्रात् यत् क्षन्तव्यः युवापत्यार्थे कौहड इति गोत्राप्रत्ययान्तात् यः इञ इति प्रत्ययः अत इञ इत्यस्मात् सूत्रात् लब्धः अथवा विहितः तस्य लुक् न भवति। अतः अत्र भेदः अस्ति। कौहडः पिता, कौहडिः पुत्रः इत्यर्थः। समीचीनम् इति अस्ति विषयः। किञ्च न च अत्र इदं शङ्कनीयं। किं तन्नाम कुहड् इति शब्दः तु अदन्तः अस्ति भोः। अतः अत्र अदन्तत्वात् इञ प्रत्ययः कुतः न उच्यते? अपत्यार्थे अपि, गोत्रापत्यार्थे अपि। इति चेत् शिवाद्यण् अत्र वर्तते। शिवादिगणे अयं कुहड् शब्दः पठितः। अतः शिवादिभ्यो तेन अत्र अणप्रत्ययः भवति इति। अतः इञ न भवति इति विशिष्टा काचित् व्यवस्था अत्र वर्तते। सम्यक्। इत्येतावदुक्त्वा ततः इदानीं प्रत्युदाहरणान्तरम् उपस्थापयति। किं पश्यन्तु। यूनि किं नाम युवार्थे विहितः यः प्रत्ययः, नाम युवापत्यार्थकः यः प्रत्ययः स च कस्मात् विधीयते? गोत्राप्रत्ययान्तात्। एवं खलु? तर्हि गोत्राप्रत्ययान्तार्थे युवार्थकः यः प्रत्ययः विहितः वर्तते अण् अथवा इञ, तस्य एव लुक् भवति, अन्यस्य न। गोत्राप्रत्ययान्तात् यदि अन्यविधः प्रत्ययः अन्यस्मिन् अर्थे प्रत्ययः यदि विहितः वर्तते तर्हि तस्य तु लुक् न भवति इति। तर्हि तत्र प्रत्युदाहरति। किं? वामरथ्याः वामरथ्यस्येति तत्र कथयति। वामरथ्यस्येति इत्यत्र मूले पृच्छति यूनि किम् अर्थात् युवापत्यार्थकस्य एव लुक् भवति, तद्भिन्नस्य न। सः स्यान्नाम गोत्राप्रत्ययान्तात्। तर्हि तत्र कथयति मूलतः नाम रूपसिद्धिं दर्शयति व्याख्याता। वामरथस्य गोत्रापत्यं वामरथ्यः। वामरथशब्दात् कथयति अग्रे कुर्वादिभ्योऽण्यः अनेन सूत्रेण ण्यप्रत्ययः भवति, तस्य य अवशिष्यते। अतः वामरथ य पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः वामरथ य भत्वात् थकारोत्तरवर्तिनः अकारस्य लोपः वामरथ य वामरथ्य सुप्रत्ययः सस्य ऋत्वे विसर्गति वामरथ्यः इति रूपं सिद्ध्यति। अग्रे उच्यते। तर्हि वामरथ्यः इति यत् साधितम् अस्माभिः अधुना तद् कीदृशं? गोत्राप्रत्ययान्तं वर्तते। सम्यक्। तर्हि तत्र कथयति वामरथ्यस्य छात्राः। इदानीं पश्यन्तु, अत्र अर्थभेदः अस्ति। अत्रैव अवधानं कर्तव्यम् अस्मिन् प्रत्युदाहरणे। किं? वामरथ्यस्य छात्राः इत्यर्थे
कण्वादिभ्यो गोत्रे इति छापवादः अण् इति। वामरथस्य छात्रः इत्यस्मिन् अर्थे तत्र कण्वादिभ्यो गोत्रे इत्यनेन सूत्रेण अण् प्रत्ययः विधीयते छप् प्रत्ययस्य अपवादः। अत्र अर्थः कः अस्ति? वामरथस्य छात्राः इति अर्थः वर्तते। सम्यक्। न तु वामरथस्य युवापत्यमिति, न तु तत्र किं वामरथस्य युवापत्यमिति अर्थः नास्ति। वामरथ्यस्य छात्रा इति अर्थः वर्तते। अत्र युवापत्यार्थविवक्षा नास्ति। अत्र अयमेव भेदः अस्ति। एवं किल? तर्हि कथयति छापवादः अण् नाम छप्रत्ययस्य अपवादः अण् अत्र प्रवर्तते। छप्रत्ययः कथं प्राप्तः? केन प्राप्तः? वृद्धात् छः इत्यनेन। एवं किल? नाम वृद्धसंज्ञा अस्ति अस्य कस्य? वामरथ इति शब्दस्य। अतः छप्रत्ययः प्राप्तः भवति। परन्तु छप्रत्ययं प्रबाध्य अत्र तस्य छात्राः इत्यस्मिन् अर्थे अण् विधीयते। तत्र कथयति तस्य अनेन लुङ् न भवति। अनेन नाम नक्षत्रियार्हणितयोनिलुगणयोः इत्यनेन तस्य अणः लुक् न भवति। कुतः? तस्य युवार्थकत्वाभावात्। अयम् अण् युवार्थकत्वेन विहितः। अयं तु वामरथ्यस्य छात्राः इत्यस्मिन् अर्थे विहितः, न तु युवापत्यार्थे। अतः एव तत्र योनि इत्युक्तं। योनि इति नोच्येत तर्हि अत्र युवप्रत्ययभिन्नप्रत्ययस्यापि लोपः स्यात्। तत्तु नापेक्षितम्। अतः तत्र वामरथ्यस्य छात्राः वामरथाः इत्येव भवति। तर्हि वामरथ्य इत्यस्मात् शब्दात् अण् प्रत्ययः भवति। पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः भवति। अलोपः भवति। यलोपः अपि भवति। हलस्तद्धितस्य इत्यनेन यकारस्यापि लोपः भवति। वामरथ वामरथ जस् प्रत्ययः बहुवचने वामरथाः इति रूपं भवति इत्यर्थः। समीचीनम्। इति सद्यः अस्य सूत्रस्य उदाहरणानि प्रत्युदाहरणानि च समाप्तानि। अत्र अग्रे मुख्यः विचारः तु इदानीम् अग्रे आरप्स्यते। सः अस्माभिः पठनीयः। यः विचारः पाणिनीयशब्दम् आदाय आरब्धः वर्तते। अद्यतनपाठम् अत्रैव उपसंहरामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु रक्ताद्यर्थकप्रकरणस्यास्य 23 पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः। एतं विषयमेव आदाय अग्रिमं च विषयं स्पष्टीकर्तुं नमः सर्वेभ्यः श्रोतृभ्यः।